नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भूटान राष्ट्रात् अनधिकृतरीत्या भारतसर्वकारं वञ्चयित्वा केरळराज्ये आगतानि 36 यानानि केन्द्रसर्वकार कस्टम्स् संघः निगृहीतवान् आसीत्। मध्यस्थेभ्यः वाहनानि सम्पादितवन्तः इति संशयात् पृथ्वीराज, दुल्खर् सल्मान्, अजित् चक्काल प्रभृतीनां गृहेषु कार्यालयेषु च कस्टम् संघः परिशोधनां कृतवान्। भूटान् राष्ट्रात् केरलं प्रति 300 वाहनानि व्याजरूपेण आगतवन्तः इति अन्वेषणसंघः न्यवेदयत्। इतरराष्ट्रेभ्यः वाहनानां प्रेषणसमये बृहत् कराः एव दातव्यः। भारतस्य समीपराष्ट्रात् भूटान् राष्ट्रात् करान् अदत्वा एव गूढसङ्घः यानानि प्रेषयन्तः भवन्ति। बृहद्धनं कररूपेण केन्द्रवित्तालये न प्राप्नुवन्ति इति गौरवतरविषयः एव। अथ एका दिल्ली वार्ता। एम्प्लॉयीस् प्रोविडेण्ट् फण्ड् ऑर्गनैजेशन् EPF अङ्गेभ्यः एका सन्तोषवार्ता। ATM द्वारा धनसम्पादनं समाहर्तुं EPF अङ्गेभ्यः शक्यन्ते। 2016 वर्षात् जनवरी मासात् आरभ्य केन्द्रसर्वकारः नूतनसौकर्यं कर्तुं निश्चिकाय। EPF संविधानं च वित्तालयरूपेण सज्जीकर्तुं ATM द्वारा धनसमाहरणं कर्तुं च शक्यते इति केन्द्र वित्त मंत्री श्री मनसुख मालव्या महोदयः प्रास्तौत्। धन्यवादः।